शतशारदाय प्रतिगृह्णामि महते वीर्याय आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि सर्वं महायुर्भूयात् सर्वमायुर्गेशं भूर्भुवस्सुवः अग्निर्धर्मेणान्नादः मृत्युर्धर्मेणान्नपतिः ब्रह्मक्षत्रज्ञस्वाहा प्रजापतिः प्रणेता बृहस्पतिः पुर एता यमः पन्थाः चन्द्रमाः पुनरसुस्वाहा अग्निरन्नादोऽन्नपतिः अन्नाद्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सोमो राजा राजपतिः राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा वरुणसम्राट् सम्राट्पतिः साम्राज्यमस्मिन् यज्ञे यजमानाय ददातु स्वाहा मित्रः क्षत्रं क्षत्रपतिः क्षत्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा इन्द्रो बलं बलपतिः बलमस्मिन् यज्ञे यजमानाय ददातु स्वाहा बृहस्पतिर्ब्रह्म ब्रह्मपतिः ब्रह्मास्मिन् यज्ञे यजमानाय ददातु स्वाहा सविता राष्ट्रगौ राष्ट्रपतिः राष्ट्रमस्मिन् यज्ञे यजमानाय ददातु स्वाहा इन्द्रो विष्पतिः विषमस्मिन् यज्ञे यजमानाय ददातु स्वाहा सरस्वती पुष्टिः पुष्टिपत्नी पुष्टिमस्मिन् यज्ञे यजमानाय ददातु स्वाहा वष्टा पशूनां मिथुनानागुं रूपकृद्रूपपतिः रूपेणास्मिन् यज्ञे यजमानाय पशून् ददातु स्वाहा एतैरायुष्कामः प्रजापशुकामो वा पुरस्ताद्दशहोतारमुदं च मुपदधाति यावत्पदम् हृदयं यजुषि पत्न्यौ च दक्षिणतः प्राञ्चं चतुर्होतारम् पश्चादुदञ्चं पञ्चहोतारम् उत्तरतः प्राञ्चकं षड्होतारम् उपरिष्टात् प्राञ्चकं सप्तहोतारम् हृदयं यजोगुंषि पत्न्यश्च यथावकाशं ग्रहान् यथावकाशं प्रतिग्रहान् लोकं पृणाश्च सर्वास्यैता देवता प्रीता अभीष्टा भवन्ति यो वैता ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् కర్తనది కుని గంటి కంటి నగములు వీడు కుంటి
Jai Jai Gopal.